नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। यह अस्माभिः कर्मवाच्यस्य लट्लकारस्य लोट्लकारस्य लृट्लकारस्य च प्रयोगः दृष्टः। अद्य ये विषयाः ज्ञातव्याः वर्तन्ते तेषु कस्मिन् कर्मणि प्रथमा भवति कर्मवाच्ये, कस्मिन् कर्मणि द्वितीया भवति इति विचारः। तर्हि गौणे कर्मणि दुह्यादे, दुह्याच पच दंड रुधि प्रच्छि ची ब्रू शासु जी मथ मुसाम इति द्वादश धातूनां प्रयोगे गौणे कर्मणि लकारः भवति। इत्युक्ते गौण कर्मणि प्रथमा विभक्ति भविष्यति। यथा देवदत्तः गां दोग्धि पयः, देवदत्तः गां पयः दोग्धि। तर्हि अस्य वाक्यस्य कर्मणि किं भविष्यति? कर्तरि तृतीया, गौणे कर्मणि प्रथमा। तथा सति देवदत्तेन गौः पयः दुह्यते। तर्हि पयः इत्यत्र का विभक्ति वर्तते? द्वितीया। गौः इत्यत्रैव प्रथमा विभक्तिः भविष्यति। एवं खलु? वामनः बलिं याचते, वामनः बलिं वसुधां याचते। अत्र कस्मिन् कर्मणि प्रथमा भविष्यति, कस्मिन् कर्मणि द्वितीया? गौणे कर्मणि प्रथमा। अवगतः अयं विषय? ह्री क्रिस नी ह्री क्रिस वह एतेषां चतुर्णां धातूनां प्रयोगे प्रधाने कर्मणि प्रथमा विभक्ति भविष्यति एवं गौणे कर्मणि द्वितीया विभक्ति। प्रधाने निह्री कृस्वहां गौणे कर्मणि दुह्यादे इति ये कहा। द्वितीयं नियमं लिखन्तु। प्रधाने नि
ह्री कृष वहाम। नियमः लिखितः तर्हि देवदत्तः बालक देवदत्तः बालकं ग्रामं नयति इति प्रयोगः वर्तते। देवदत्तः बालकं ग्रामं नयति इति प्रयोगः वर्तते। कर्मवाच्ये गौणे कर्मणि दुह्यादे प्रधाने निह्री कृस्वहाम। देवदत्तः बालकं ग्रामं नयति। अत्र प्रधान कर्म किं वर्तते? बालकः। एकं कर्म वर्तते ग्रामः, अपरं कर्म वर्तते बालकः। किं कर्म प्रधानं वर्तते, किं कर्म गौणं वर्तते? तर्हि जिस कर्म के आगे से चिन्ह लगा हो अथवा छिपा हो, वो चिन्ह लगा हो अथवा छिपा हो, उस कर्म को प्रधान कर्म समझना। प्रधान कर्म इत्युक्ते जिस कर्म के आगे को चिन्ह लगा, को, उसी को प्रधान कर्म समझना चाहिए। वस्तुतः अकथितं च इति सूत्रेण यस्य कर्म संज्ञा भवति तत्कर्म गौण कर्म भवति। किंतु भवतां बोधनाय जिस कर्म के आगे को चिन्ह लगा हो अथवा छिपा हो तत्कर्म प्रधान कर्म। बहुत्र जिस कर्म के आगे भाषायाम से लगा हो वह गौण कर्म। गाय से पय को दुहता है, तर्हि से चिन्हम कुत्र अस्ति? तर्हि गौः कीदृशं कर्म वर्तते? गौण कर्म। प्रधानं कर्म किमस्ति? बलि से वसुधा को मांगता है, तर्हि गौण कर्म किं वर्तते? प्रधानं कर्म किं वर्तते? वसुधाम। एवं खलु? अयं सामान्य नियमः। यदि व्याकरण शास्त्रानुसारेण नियमः अवगन्तव्यश्चेत् यस्य अकथितञ्च इत्यादि सूत्रैः कर्म संज्ञा भवति। इत्यादि इत्युक्ते अकथितञ्च गति बुद्धि प्रत्यवसानार्थ शब्द कर्मा कर्मकाणाम अणिकर्ता सणौ इत्यादि सूत्रैः यस्य कर्म संज्ञा भवति तत्कर्म गौणं कर्म कथ्यते। कर्तुरीप्सिततमं कर्म इति सूत्रेण यस्य कर्म संज्ञा भवति तत्कर्म प्रधानं कर्म कथ्यते। तर्हि नी ह्री कृस् वः एतेषां चतुर्णां धातूनां प्रयोगे प्रधाने कर्मणि प्रथमा विभक्ति भविष्यति, गौणे कर्मणि द्वितीया विभक्ति। तर्हि देवदत्तः बालकं ग्रामं नयति। देवदत्तः देवदत्तेन इति प्रयोगः। एवं खलु?
एवमेव वह धातोः देवदत्तः देवदत्तः छात्रं ग्रामं वहति। उह्यते वह धातोः उह्यते एवं खलु। देवदत्तः पुस्तकं ग्रामं हरति। देवदत्तः ग्रंथं ग्रामं कर्षति। बहु उत्तमम्। अन्ये ये धातवः वर्तन्ते गत्यर्थकाः, ज्ञानार्थकाः, भक्षणार्थकाः, तत्र निजेक्षया, निजेक्षया इत्युक्ते यथा भवताम् इच्छा वर्तते तथा गौणे कर्मणि अपि प्रथमा विभक्तिः कर्तुं शक्यते, प्रधाने कर्मणि अपि प्रथमा विभक्तिः कर्तुं शक्यते। यथा अध्यापकः छात्रं पाठं ज्ञापयति। अध्यापकः छात्रं पाठं ज्ञापयति। कर्मणि प्रयोगः ज्ञाप्यते अथवा पाठः ज्ञाप्यते। तर्हि निजेक्षया इत्युक्ते भवतां स्वेच्छया एकदा प्रधाने कर्मणि प्रथमा भविष्यति अथवा गौणे कर्मणि प्रथमा विभक्तिः भविष्यति। एवमेव एवं एकस्मिन् एव वाक्ये इद एकमेव वाक्यं वर्तते। कुत्र? यत्र भक्षणार्थकः धातुः वर्तते, ज्ञानार्थकः धातुः वर्तते। किं किम् एवं ण्यन्ते तत्र प्रधाने कर्मणि अपि प्रथमा विभक्तिः कर्तुं शक्यते अथ च गौणे कर्मणि अपि प्रथमा विभक्तिः कर्तुं शक्यते। तर्हि अडियन्तस्थले एवं खलु। यतोहि अडियन्तस्थले यत्र द्वे कर्माणि संभवतः दुह्याच इत्यादि षोडश धातूनां योगे तत्र तु व्यवस्था दत्ता। दुह्याच इत्यादि द्वादश धातूनां प्रयोगे गौणे कर्मणि प्रथमा विभक्तिः, प्रधाने ह्री कृस वह नी इति चतुर्णां धातूनां प्रयोगे प्रधाने। तर्हि एतदतिरिक्तम् अण्यन्तावस्थायां द्विकर्मकाः धातवः न वर्तन्ते। पूर्वम् अस्माभिः आलोचितम् अण्यन्तावस्थायां सर्वेपि सकर्मकाः धातवः द्विकर्मकाः भवन्ति। एवं खलु। तर्हि भक्षणार्थकः धातुः अपि अण्यन्तावस्थायां द्विकर्मकः भविष्यति, ज्ञानार्थकः धातुः अपि अण्यन्तावस्थायां द्विकर्मकः भविष्यति। तर्हि तत्रापि एकम् अण्यन्तावस्थायाम् एकं प्रधानं कर्म वर्तते, अपरम् अप्रधानं कर्म वर्तते चेत् प्रधाने कर्मणि अपि प्रथमा विभक्तिः कर्तुं शक्यते अण्यन्तावस्थायां। यथा अध्यापकः छात्रम् अनुवादं ज्ञापयति अस्ति खलु। अत्र अण्यन्तावस्था वर्तते। तर्हि द्वे कर्माणि स्तः। छात्र इति एकं कर्म, द्वितीयम् अनुवाद इति द्वितीयं कर्म। तर्हि निजेक्षया स्वेच्छया छात्र शब्दात् अपि प्रथमा विभक्तिः कर्तुं शक्यते। तस्मिन्नेव वाक्ये विकल्पेन अनुवाद शब्दात् अपि प्रथमा विभक्तिः कर्तुं शक्यते निजेक्षया। किन्तु यदा छात्र शब्दात् प्रथमा कर्तव्या तदा अनुवाद शब्दात् द्वितीया, यदा अनुवाद शब्दात् द्वितीया कर्तव्या तदा छात्र शब्दात्
प्रथमा एवं खलु तर्हि अध्यापकः कक्षायां छात्रम् अनुवादं ज्ञापयति कर्मणि कीदृशः प्रयोगः भविष्यति ज्ञाप्यते अथवा माता पुत्रम अन्नम भोजयति हाँ मात्रा हाँ अथवा भोज्यते एवं खलु तर्हि ह्रियन्ते कर्मणि एतादृशी व्यवस्था वर्तते पूर्ववत् लोट लकारस्य विधिलिंग लकारस्य लंग लकारस्य लृंग लकारस्य च यथा कर्तृवाच्ये प्रयोगः भवति स्म यथा इत्युक्ते यस्मिन् अर्थे प्रयोगः भवति स्म तस्मिन् एव अर्थे कर्मणि अपि प्रयोगः भविष्यति तर्हि लोट लकारस्य कर्तृवाच्ये कथं प्रयोगः भवति स्म आज्ञा देने आज्ञा लेने एवं निवेदन करने के अर्थ में तर्हि गम धातुः अस्ति तस्य कर्मणि लोट लकारे गम्यताम् गम्यताम् तरी आप यहां से जाइए किम भविष्यति आप वहां से यहां आइए तुम यहां से वहां जाओ तुम न न त्वया अस्ति खलु तर्हि कर्म अत्र न प्रयुक्तमस्ति चेत् क्रिया प्रथम पुरुष एकवचनस्यैव भविष्यति कर्मणि तु कर्मणः अनुसारेण क्रिया भवति खलु या अत्र तु किमपि कर्म न प्रयुक्तं वर्तते तर्हि क्रिया कुत्रत्या भविष्यति प्रथम पुरुष एकवचनस्य तर्हि किं भविष्यति तुम यहां से वहां जाओ त्वया इतः तत्र गम्यताम् गम्यस्व गम्यताम् गम्यस्व कः उक्तवान् न हाँ अब किंतु अत्र त्वं तु कर्म न वर्तते अत्र कर्म एव नास्ति यस्मिन् वाक्ये कर्मणि कर्म न प्रयुक्तं वर्तते तदा प्रथम पुरुष एकवचनस्यैव प्रयोगः तुम सब यहां से जाओ तुम सब कर्मणि युष्माभिः इतः गम्यताम् हम सब यहां से जाऊं गम्यताम् अस्माभिः इतः गम्यताम् एवमेव विधि लिंग लकारे आपको यहां से जाना चाहिए भवता इतः गम्येता एवं खलु भवता इतः गम्येता तुमको यहां से जाना चाहिए किसको यहां से जाना चाहिए परीक्षा काल में विद्यार्थियों को पढ़ना चाहिए पठ्येत परीक्षा काले छात्रैः पठ्येत मुझको रात्रि में भोजन नहीं करना चाहिए मया
न क्रिय धातोः प्रयोग क्रियताम्। मुझको रात्रि में भोजन नहीं करना चाहिए। मया रात्रि काले भोजनम न क्रियेत। मुझको ऐसा नहीं बोलना चाहिए। एतादृशम न उच्येत। लिंग लकारे मैं अनुवाद बोलता तो आप सुनते। मया अनुवादः अवदिष्यत। मया अनुवादः तर्हि भवता अश्रोष्यत। मैं संस्कृत बोलता तो आप सुनते। अश्रोष्यता एवं खलु तर्हि कस्य कस्य प्रयोगः जातः? लोट लकारस्य, विधिलिंग लकारस्य, लृंग लकारस्य। लंग लकारस्य प्रयोगः भूतकाले एव भवति। यथा मैं विद्यालय गया, मया विद्यालयः अगम्येत एवं खलु तर्हि एवं प्रकारेण षड् लकाराणां प्रयोगः भवति। ततः परं कृदन्त स्थले येषां कृदन्त शब्दानां प्रयोगः भवति तेषु वर्तते अक्त्वा प्रत्ययः, तुमुन् प्रत्ययः एवं खलु तर्हि तुमुन् प्रत्ययस्य प्रयोगः कुत्र भवति? हिंदी किसको किसको समझ में आती है? आपको भवान हिंदी में न जानाति तथा सम्यक न जाना किम किम अस्तु अस्तु। तर्हि तुमुन् प्रत्ययस्य प्रयोगः कर, करना, करने के लिए, कर, करना, करने के लिए। सभी धातुओं के आगे जितने क्रिया रूप है उसमें जो भी क्रिया रूप है, एक क्रिया रूप कोई आप बोले, जैसे क्री का हमने बोला कर, उसी तरह कोई दूसरा धातु का बोलिए, पठ धातु। तो पढ़, पढ़ना, पढ़ने के लिए। बद धातु का बोल, बोलना, बोलने के लिए। लिख धातु का तरी वाक्य यदि लिख, लिखना, लिखने के लिए, इनमें से कोई एक आए तो तुमुन् प्रत्यय का प्रयोग करना चाहिए। क्रम से हम बताते हैं। जैसे कर, कर के लिए क्री धातु, वाक्य में कैसा प्रयोग होगा? वह कार्य कर सकता है। सह कार्यम कर्तुम शक्नोति। वह कर इत्यस्य प्रयोगः जाता खलु। वह कार्य करना चाहता है। करना एतस्य कृतेपि कर्तुम इत्यस्य प्रयोगः आगतः करने के लिए। वह कार्य करने के लिए जाता है। तर्हि कस्य कस्य कृते कर्तुम इत्यस्य प्रयोगः आगतः। एवमेव यदा पठ माने पढ़, पढ़ना, पढ़ने के लिए, एते त्रयः शब्दाः भाषाया वंग भाषायामपि एतादृशं वाक्यं प्रयुज्यते न वा? तर्हि तत्रापि
तुमुन् प्रत्ययस्य प्रयोगः भविष्यति संस्कृत भाषायाम। छात्र अनुवाद बोल सकता है। छात्र संस्कृत बोलना चाहता है। छात्र संस्कृत बोलने के लिए कक्षा में जाते हैं। मैं संस्कृत सुन सकता हूं। कौन अच्छी तरह संस्कृत बोल सकता है? वह पैसा मांग सकता है। याचितुम, याचितुम शक्नोति, मैं आपकी बात मान सकता हूं। मंतुम, वह 10 बजे सो सकता है। शेतुम, सह 10 वादने, मैं 4 बजे जग सकता हूं। जागृ धातु हो प्रयोग क्रियता। जागृतुम शक्नोति, अहम शक्नोमि। वह पुस्तक ले जा सकता है। वह जल ले आ सकता है। तुम कथा कह सकते हो। मैं संस्कृत बोल सकूंगा। शक्ष्यामि, अहम संस्कृतम। अध्यापक प्रश्न पूछ सकता है। शक्नोति अथवा पूछ सकेगा, तदा शक्ष्यति। अध्यापक प्रश्न पूछ सकेगा। छात्र धन दे सकता है। मैं धन देना चाहता हूं। मैं धन देने के लिए जाता हूं। वह विद्या ले सकता है। हम सब प्रसाद ग्रहण कर सकते हैं। ग्रहीतुम वयम अस्ति शक्नुमः। हम सब भोजन ग्रहण कर सकेंगे। ग्रहीतुम शक्ष्यामः। तर्हि तुमुन् प्रत्ययस्य प्रयोगः जातः अक्त्वा प्रत्ययस्य। अक्त्वा प्रत्ययस्य प्रयोगः कुत्र भवति? यत्र एकः कर्ता भवति, द्वे क्रिये स्तः, तत्र पूर्व कालिकी या क्रिया तद्वाचका धातुः अक्त्वा प्रत्ययस्य प्रयोगः। यथा
देवदत्त पढ़कर खाता है। अत्र द्वे क्रियस्तः, एका क्रिया पठन क्रिया, अपरा क्रिया खादन क्रिया। द्वयोः क्रिययोः कर्ता एकः एव अस्ति, देवदत्तः। एवं खलु? तर्हि अत्र पूर्वकालिकी क्रिया का अस्ति? पठन क्रिया। अतः पठ धातोः अक्त्वा प्रत्ययः भविष्यति। तर्हि देवदत्तः पठित्वा भुङ्क्ते, देवदत्त पढ़कर खाता है। अनुवादः कः भविष्यति? खादति। मैं सोकर नहीं खाता हूं, वह मांग कर जाता है। मैं लिखकर पढ़ता हूं। क्या तुम लिखकर पढ़ोगे? किम त्वम पठिष्यसि? किम त्वम लिखित्वा पठिष्यसि? वह देख कर बोलेगा। वदिष्यति, वच धातु यदा अस्ति तदा वक्ष्यति, वद धातु यदा वर्तते तदा वदिष्यति। मैं देख कर नहीं बोलूंगा, मुझको सुनकर बोलना चाहिए। हाँ साधु, अहम श्रुत्वा, सभी लोग नहीं बोल रहे हो। अहम श्रुत्वा वदेयम, उसने देखकर संस्कृत बोला। अवदत्, सह दृष्ट्वा संस्कृतम अवदत्, मैं सुनकर संस्कृत नहीं बोला। अक्त्वा प्रत्यय से प्रयोग जाता है। यदा धातोः पूर्वम उपसर्गस्य प्रयोगः भवति तदा अक्त्वः स्थाने ल्यप भवति। धातोः पूर्व यदा पठित्वा अस्ति खलु, यदि कश्चन उपसर्गः प्रयुज्यते, यदा सम पठ तदा अक्त्वा न भविष्यति, तस्य अर्थः तस्य अक्त्वः स्थाने ल्यप भविष्यति। संपठ्य, अच्छी तरह से पढ़ करके। वह अच्छी तरह पढ़ता, अच्छी तरह पढ़कर जाता है। न सह संपठ्य गच्छति। यदा धातोः पूर्वम उपसर्गः भवति तदा अर्थः स एव, किंतु अक्त्वः स्थाने ल्यप भवति। ल्यप इत्युक्ते यकारः, तर्हि त्वा इत्यस्य स्थाने यकारः योजनीयः। यदा पठ इत्यस्मात् त्वा योज्यते स्म तदा किं भवति? पठित्वा। इदानीं त्व प्रत्ययः न प्रयोक्तव्यः, य, तर्हि सम पठ य संपठ्य। अस्यापि अयमेव अर्थः, अच्छी तरह पढ़कर। वह अच्छी तरह पढ़कर जाता है। वह अच्छी तरह मांग कर खाता है। संयाच्य खादति, सह संयाच्य खादति। वह अच्छी तरह सुनकर बोलता है। संश्रुत्वा कह उक्तवान। संश्रुत्य, संश्रुत्य,
सः वदति। किं किं कः सन्देहः? वदतु। न न न, धातुरेव अर्थः वर्तते, उपसर्गस्तु तात्पर्यग्राहकः। धातोः एव अर्थः अस्ति, किन्तु उपसर्गः तात्पर्यग्राहकः भवति। उपसर्गस्य न कोऽपि अर्थः, उपसर्गबलात् धातोः अर्थे परिवर्तनं भवति। एतत् भवन्तः अग्रे ज्ञास्यन्ति सिद्धान्तकौमुद्याः तृतीय खण्डे। उपसर्गेण धात्वर्थः बलादन्यत्र नीयते अस्ति खलु। एवमेव भूषणसारे निपातार्थ प्रकरणे भवन्तः ज्ञास्यन्ति निपातानां द्योतकत्वं वर्तते अथवा निपातानां वाचकत्वम् अस्ति। एवं खलु। द्योतकत्वं वर्तते चेत् उपसर्गः अपि निपातसंज्ञकः, उपसर्गस्य निपातसंज्ञा भवति न वा? अतः उपसर्गः अपि द्योतकः एव वर्तते, धातोरेव तादृशः अर्थः वाच्यः। तर्हि वह पृच्छन्तु, न प्रष्टव्यम्। वह अच्छी तरह लिखकर बोलता है, वदति। तर्हि ल्यप् इत्यस्यापि प्रयोगः ज्ञातः। अन्यः प्रत्ययः भवति क्षत्री शानच्, एवं खलु। तर्हि भवत् शब्दस्य रूपं कंठस्थं वर्तते। एकवारं श्रावयन्तु पुल्लिंगे। भवान् न संबोधनं न भवति। एवमेव यदा धातोः शत्री प्रत्ययः भवति तदा पुल्लिंगे भवत् शब्दवत् शत्री प्रत्ययान्त शब्दानां रूपाणि प्रचलन्ति। तर्हि भवान् भवन्तु अस्ति खलु। तर्हि पठ धातोः शत्री प्रत्ययः क्रियते चेत् किं रूपं? पठन्। किं रूपं? क्री धातोः शत्री प्रत्ययः क्रियते चेत् किं रूपं? बद धातोः शत्री प्रत्ययः क्रियते चेत् वदन्। याच धातोः शत्री प्रत्ययः न भवति, अग्रे अहं ज्ञापयिष्यामि सानच् प्रत्यय पाठन समये। पश्य दृश्य धातोः शत्री प्रत्ययः भवति चेत् पश्यन्, एवं खलु। तर्हि एकैकस्य शत्री प्रत्ययान्त रूपस्य प्रयोगं वयं कुर्मः। तर्हि कुर्वन्, कुर्वन् इत्यस्य रूपं कथं भवति? हाँ, तर्हि कुर्वन् इत्यस्य कदा प्रयोगः? करते हुए। कुर्वन् इत्यस्य प्रयोगः यदा हिन्द्यां भाषायां कर रहा भवति तदापि कुर्वन् इत्यस्य प्रयोगः। करते हुए अयम् अर्थः भवति तदापि कुर्वन् इत्यस्य प्रयोगः। एवं खलु। वह कार्य कर रहा है।
वे दोनों कार्य कर रहे हैं, वे सब कार्य कर रहे हैं। कार्य कर रहे छात्र को मैं देखता हूं। कार्य कर रहे इदम विशेषणम अस्ति कुत्र छात्रस्य, तर्हि छात्रे या विभक्ति भविष्यति सा एव विभक्ति कुर्वत् शब्द कार्यं कुर्वत् शब्दादपि सा एव विभक्ति भविष्यति। तर्हि छात्र को देखता हूं, अत्र छात्र शब्दात् द्वितीया विभक्ति भवति चेत् कुर्वत् शब्दात् अपि, तर्हि कार्यं कुर्वन्तं छात्रं पश्यामि, कार्य कर रहे दो छात्रों को देखता हूं। कार्य कर रहे छात्रों को देखता हूं। पुनः पुनः वदतु। कार्य कर रहे छात्र के साथ अंकुर विद्यालय जाता है। इधर नहीं बोला, बदतु मेरा गला जाम हो गया बोलते बोलते, ये सब बोल ही नहीं रहा। कार्य कर रहे छात्र के साथ, भवान कुपिता हस्ति किम, कार्य कर रहे छात्र के साथ अंकुर जाता है। अंकुरः गच्छति। कार्य कर रहे दो छात्र के साथ सौम्य पढ़ता है। छात्राभ्याम कार्यम सह अंकुरः गच्छति। पुनः एक बार मध्ये स्टॉप भवति। हाँ, अंकुरः विद्यालयम गच्छति। कार्य कर रहे छात्रों के साथ मैं भी कार्य करता हूं। कुर्वद्भिः, अहम कार्यम करोमि। संस्कृत कार्य कर रहे छात्र को अध्यापक आशीर्वाद देता है। कार्य कर रहे छात्र को अध्यापक आशीर्वाद देता। दायोगे का विभक्ति ही चतुर्थी, तरी छात्राय आशीर्वादम ददाति। कार्यम कुर्वते। हाँ, आशीर्वादम ददाति। कार्य कर रहे दो छात्रों को अध्यापक पुरस्कार देता है। पुरस्कारम ददाति। कार्य कर रहे छात्रों को, कार्य कर रहे छात्रों को मोदक अच्छा लगता है। रुच धातु योगे चतुर्थी। कार्य कर रहे छात्रों को मोदक अच्छा लगता है। छात्रेभ्यः मोदकम रोचते। कार्य कर रहे अध्यापक से मैं पढ़ता हूं। जिससे पढ़ा जाए पंचमी। कार्य कर रहे अध्यापक से मैं पढ़ता हूं।
कार्य कर रहे दो अध्यापकों से मैं संस्कृत सुनता हूं। शृणोमि, यस्मात् श्रूयते ततः अपि पंचमी। कार्य कर रहे अध्यापकों से मैं वेद मंत्र सुनता हूं। अध्यापकेभ्यः अहम शृणोमि। कार्य कर रहे छात्र का यह पुस्तक है। पूर्वतः छात्रस्य इदं पुस्तकम अस्ति। कार्य कर रहे दो छात्रों का वह घर है। तद्गृहम अस्ति। कार्य कर रहे छात्रों का यह पुस्तक नहीं है। कार्यम पूर्वताम छात्राणाम इदम पुस्तकम नास्ति। कार्य कर रहे छात्र में बहुत गुण हैं। बहवः गुणाः सन्ति। कार्य कर रहे दो छात्रों में दोष है। दोषः विद्यते। कार्य कर रहे छात्रों में से दूसरा सौम्य है। छात्रेषु द्वितीयः अस्ति। तर्हि सप्तविभक्तीनां प्रयोगः जातः। एवमेव इदानीं सप्तविभक्तिषु एकैकस्य धातोः शत्रुप्रत्ययान्तस्य धातोः प्रयोगः करणीयः। एवं खलु क्रीधातोः प्रयोगः कृतः। अत्र भवतां कश्चन प्रश्नः अस्ति। इदानीं पठ धातोः प्रयोगः। एवं खलु तर्हि एकं रूपम् एते वदिष्यन्ति, अपरम् एकमहं हिन्द्यां वदामि, तदनन्तरम् एते वदिष्यन्ति, पुनः भवन्तः वदिष्यन्ति। एवं खलु वह पढ़ रहा है, सः पठन् अस्ति। वदतु। वे दोनों पढ़ रहे हैं। द्वितीय पठन्तं छात्रम् अहं पश्यामि। पुस्तक एक कर्म जोड़ दीजिए। संस्कृतम पठन्तौ छात्रौ अहम पश्यामि। संस्कृतम पठता छात्रेण अहम शृणोमि चेत पंचमी भविष्यति। तृतीया विभक्तेः प्रयोगः करणीयः वर्तते। अतः सह योगे तृतीया। न संपूर्णं वाक्यं वदतु। संस्कृतं पठता पठद्भ्यां पठद्भिः चतुर्थी। हाँ
गुणाः सन्ति। हाँ, इदानीम् अन्यस्य धातोः वद धातोः भवतु। सः वदन् अस्ति। आंग्ल भाषां वदन्तं छात्रं पश्यामि। हाँ, द्वितीया बहुवचने आंग्ल भाषां वदतः छात्रान् पश्यामि। छात्रेण सह। हाँ, आज ये पक्ष कमजोर पड़ रहा है। काहे भाई? भवान भवतां पक्षः दुर्बलः प्रतिभाति। त्रुटिः नास्ति। एवं, बहु उत्तम। तदनन्तरं स्त्रीलिंगे भवत् शब्दस्य स्त्रीलिंगे रूपं किं भवति? भवति। कथं रूपं प्रचलति एकवारं सर्वे श्रावयन्तु। भवतीं, भवत्यः, हाँ हाँ, भवतीभ्यां, भवतीभिः, भवत्यै, भवतीभ्यां, भवतीभिः, भवतीभ्यः। पुनः रूपम कंठ, नदी शब्दस्य रूपम कंठस्थम् अस्ति। नदी शब्दस्य वदतु। हाँ हाँ, एते नदी शब्दस्य वदिष्यन्ति, भवन्तः भवती शब्दस्य, तद्वदेव प्रचलति। नदी
इदानीं पठन्ति इत्यस्य इदानीं वाक्ये प्रयोगः गीता अथवा सीता संस्कृतं पठन्ति अस्ति बालिका संस्कृतं पठन्ति अस्ति द्विवचन बालिकां अहम पश्यामि हाँ बालिके हाँ बालिकां बालिके हाँ न केवलं द्विवचन द्वितीया द्विवचन पर्यन्तमेव नुम् भवति तदनन्तरं नुम् न भवति एवं खलु सर्वनाम स्थाने चा धातोः केवलं सर्वनाम स्थान संज्ञक प्रत्यय परत एव नुम् भवति तर्हि सु औ जस् अम् औट् एतावत् पर्यन्तमेव नुम् ततः अनन्तरं नुम् न भविष्यति एवं खलु तर्हि द्वितीया द्विवचने केवलं पठतीः हाँ संस्कृतं सह अहम गच्छामि अग्रे पठतीभ्यां नदीभ्यां हाँ हाँ पुस्तकं ददामि बालिकायाः गानं शृणोमि श्लोकं शृणोमि पुनः नदीभ्यः पठतीभ्यः हाँ पठत्याः बालिकायाः इदं पुस्तकम् अस्ति द्विवचने नद्योः गुणाः सन्ति हाँ एवं आत्मने पदी यह धातु भवति
तस्मात् धातोः शानच प्रत्ययः भवति। परस्मै पद धातोः क्षत्री प्रत्ययः, आत्मने पद धातोः शानच प्रत्ययः। न अवगतवान्? आत्मने पद धातोः कः? यथा शेते, सेते शयाते सेरते सेसे शयाते सेध्वे शये से वहे से एधते एधेते एधन्ते, याचते वर्धते, एवं खलु। इदानीं यस्मिन् अर्थे क्षत्रि प्रत्ययस्य प्रयोगः तस्मिन्नेव अर्थे शानच प्रत्ययस्यापि प्रयोगः भवति। लटः सत्रिशानचौ अप्रथमा समानाधिकरणे, तर्हि लडर्थे सत्रि प्रत्ययस्य प्रयोगः, तर्हि लडर्थे एव सानच प्रत्ययस्य प्रयोगः। केवलं भेदः कुत्र अस्ति? यदा परस्मै पद धातोः क्षत्री प्रत्ययः भवति, आत्मने पद धातोः शानच प्रत्ययः भवति। सानच प्रत्ययः यदा भवति तर्हि सानच प्रत्ययान्तस्य रूपं पुल्लिंगे बालकवत्, स्त्रीलिंगे बालिकावत्। यथा शिंग धातुः, शिंग धातुः परस्मैपदी अस्ति, आत्मनेपदी वा? तर्हि आत्मनेपदी धातोः कः प्रत्ययः भविष्यति? सत्री प्रत्यय, सानच प्रत्यय। तदा शयानः इति रूपं। किं रूपं? तस्य रूपं कथं पुल्लिंगे भवति? बालकवत्। तर्हि शयानः इत्यस्य एकवारं रूपं चालयन्तु। शयानेन एधमानः, एधमानैः, मन्यमानः, मन धातोः सानच प्रत्यये मन्यमानः। वर्धमानः, याचमानः,
इदानीं प्रथमः आसीत् शयानः, तस्य वाक्य प्रयोगः। बालक सो रहा है, बालक सुख से सो रहा है, बालकः सुखं शयानः अस्ति, बालकः सुखं क्रियाविशेषणमस्ति, क्रियाविशेषणस्थले द्वितीया, तर्हि बालक सुख से सो रहा है, दो बालक सुख से सो रहे हैं, बहुत बालक सुख से सो रहे हैं, सुख से सो रहे बालक को मैं देखता हूं, सुख से सो रहे दो बालक को मैं देखता हूं, सुख से सो रहे बालकों को मैं देखता हूं, सुख से सो रहे बालक के साथ ना, सुख से मैं सो रहा हूं नहीं, सुख से निद्रा याति किम, सुख से सो रहे बालक के साथ मैं जागता हूं, सुखम जागर्मी, सुख से सो रहे दो बालकों के साथ देवदत्त जागता है, सुख से सो रहे बालकों के साथ अंकुर पढ़ता है, सुख से सो रहे बालकों को निद्रा अच्छी लगती है, सुख से सो रहे बालक को निद्रा अच्छी लगती है, सुखम शयानाय द्विवचने, बहुवचने, सुख से सो रहे बालक से अंकुर गीत सुनता है, द्विवचने, सुख से सो रहे बालक का ज्ञान नहीं होता है, सप्तम्या सुखम गुणः न वर्तते, याचमानः बालक पुस्तक मांग रहा है, द्विवचने, याचमाने पुस्तके अत्र द्विवचनं भवति किन्तु याचमानम् इत्यत्र एकवचनमेव, पुस्तके याचमा न पुस्तके इत्यत्र द्विवचनं भविष्यति, पुस्तकं पुस्तके पुस्तकानि याचमानः
पुस्तकम याचमानः, पुस्तके याचमानः, पुस्तकानि याचमानः। किन्तु याचमानः इति यत्र विशेषणमस्ति तत्र या विभक्तिः सा एव विभक्ति याचमान शब्दात् अपि भविष्यति। तर्हि तैः पुस्तकं याचमानं बालकं पश्यामि, भवद्भिः द्विवचने प्रयोगः कर्तव्यः। याचमानौ द्वितीया द्विवचने, तर्हि किं भविष्यति? पुस्तकं बहुवचने ददामि। हाँ किं किं ऋणं नास्ति। हाँ अस्तु। हाँ संस्कृत बोल रहे हम लोगों के, संस्कृत बोल रहे हम लोगों के 6 मास बीत गए। संस्कृतम हम लोगों के, अत्र षष्ठी बहुवचनमस्ति, तर्हि किं रूपं भविष्यति? अस्माकं। तर्हि संस्कृतं वदत् इति विशेषणम् अस्ति, तत्रापि का विभक्ति भविष्यति? तर्हि उच्यता षड् मासाः अतीताः। व्याकरण पढ़ रहे हम लोगों के 2 वर्ष बीत गए। न पुनः संपूर्णं वाक्यं वदतु। अर्धं तैः उच्यते, अर्धं भवद्भिः उच्यते। हाँ एकवारं सम्यक्तया वदतु। मास संस्कृतं पठताम् अस्माकं मासद्वयम् अतीतम् इति क्षत्रि प्रत्यय एवमेव वर्धमानः, याचमानः, शयानः, एधमानः इत्यादि शानच् प्रत्ययानामपि प्रयोगः करणीयः। एवं खलु? इतः परं भविष्यकाले कथं क्षत्रि प्रत्ययस्य प्रयोगः, शानच् प्रत्ययस्य प्रयोगः इति श्वः वयं द्रक्ष्यामः। वदतु। क्रिया विशेषणं किम् अस्ति? किं किं? तत्र सुखं शयानः इत्यत्र सुखम् इति क्रिया विशेषणं कथं भवति? यतोहि सुखं शयने विशेषणं वर्तते। यत् क्रिया विशेषणं भवति तादृशस्थले क्रिया विशेषणानां क्लीवत्वं, कर्मत्वं, एकत्वं च इति विशेषानुशासनं वर्तते। अनेन अनुशासनेन
क्रिया विशेषण स्थले द्वितीया विभक्तेः एकवचनस्य प्रत्ययस्य प्रयोगः भवति। परन्तु शयन इत्यत्र तु सुख विभक्तिः अस्ति, तत्र क्रिया किमर्थं? सत्यं, क्रिया वर्तते शयन क्रिया। शयानः इत्यत्र सिंह धातुः वर्तते, अनेन च धातुना एका क्रिया बोध्यते खलु। सानच प्रत्ययेन तु कर्ता बोध्यते, सिंह धातुना का बोध्यते? कर्ता। सिंह धातु कम बोधयति? क्रिया क्रियां बोधयति। तर्हि सिंह धातु बोध्यायां क्रियायां सुखम इति विशेषणं वर्तते। शयानः इत्यत्र द्वौ अंशौ स्तः, सिंह धातुः शानच प्रत्ययः। सानच प्रत्ययस्य अर्थः कर्ता, सिंह धातोः अर्थः शयन क्रिया। तर्हि सिंह धात्वर्थ शयन क्रियायां सुखम इति विशेषणं वर्तते। द्रुतं धावति, स्तोकं पचति, मंदम हसति, मंदम मंदम नुदति पवनश्चानुकूलो यथा त्वाम। न पठितवन्तः? अधुनापि न पठितं। मेघदूते मंदम मंदम नुदति पवनश्चानुकूलो यथा त्वाम। तर्हि मंदम मंदम इति कुत्र विशेषणमस्ति? क्रिया विशेषणमस्ति। एवं खलु? सर्वत्र क्रिया विशेषण स्थले द्वितीया एव भवति। स्तोकम पचति, थोड़ा पकाता, थोड़ा बोलता है। स्वल्पम इति कुत्र विशेषणमस्ति? वदन क्रियायां विशेषणमस्ति। स्वल्पत्वं वक्तरि विशेषणं न वर्तते। भवान् स्वल्पः अस्ति किम्? पूर्णः वर्तते भवान् तु। केवलं क्रियायां स्वल्पत्वं विशेषणमस्ति, अतः स्वल्पं वदति, मंदं हसति। हाँ, हाँ, सत्यं। तत्र क्रिया किमर्थं वदामः? क्रिया कुत्र भवति? यत्र धातोः प्रयोगः सुबन्त स्थलं भवतु तिङन्त स्थलं वा भवतु। यदि धातोः प्रयोगः वर्तते चेत् नूनं क्रिया बुध्यते। क्रियावाचकः कः अस्ति? धातुः। एवं खलु? धातुः यदि अस्ति चेत् क्रिया वाच्या भवति। तिङन्त स्थलं भवतु, सुबन्त स्थलं भवतु, अथवा तद्धित स्थलं भवतु। एवं खलु? तर्हि शयानः इत्यत्र धातुः अस्ति न वा? अस्ति। कथम् अस्ति? शिङ् धातु वर्तते, शानच् प्रत्ययः अस्ति। तर्हि शिङ् प्लस सानच् इज इक्वल टू शयानः। एवं खलु? तर्हि अत्र धातुः अस्ति न वा? अस्ति। अतः क्रियायाः बोधः भवति। शेते इत्यत्रापि शिङ् धातुः अस्ति, अतः क्रियायाः बोधः भवति। तर्हि क्रियाबोधं प्रति किं कारणं? धातोः प्रयोगः कारणं। धातोः प्रयोगः अस्ति चेत् क्रियायाः बोधः भवति। तर्हि अत्र शयान इति धातुः अस्ति। शयान इत्यत्र शिङ् धातुः वर्तते। तर्हि शानच् प्रत्ययेन यदा वाक्यं करोमि ततः शयानः ततः परम् अस्ति इति क्रिया योजयामि। किमर्थम्? एवं शयानः अस्ति। अत्र शयानः इत्यनेन कः अर्थः बुध्यते? शयनकर्ता। शयानः इत्यनेन तिङन्तस्थले किं भवति? क्रिया प्रधानतया बोधे भासते, कृदन्तस्थले क्रिया विशेषणतया कृत् प्रत्ययार्थे अन्वेति। तावान् एव भेदः। एवञ्च शयानः इत्यस्य कः अर्थः? शयनकर्ता। शयानः इति विशेषणं वर्तते कुत्र? छात्रे। शयनकर्ता छात्रः। इदानीं छात्रस्य क्रियया, छात्रनिष्ठा या क्रिया वर्तते तस्याः क्रियायाः बोधनार्थम् अस्ति इत्यस्य प्रयोगः। तर्हि शयनकर्ता छात्रः अस्ति। एवं खलु? तर्हि अत्र यदा शयानं छात्रं पश्यामि, तर्हि पश्यामि इत्यत्र यः दृश्यधातुः वर्तते तेन दृश्यधातुना बोध्यमाना या क्रिया, सा क्रिया अहं पदार्थे अस्ति।
अहम शयानम छात्रम पश्यामि। छात्र निष्ठा शयन क्रिया वर्तते, छात्रे एव शयन क्रिया विशेषणतया भासते। अवगतवान्? यह पश्यति तत्र शयन क्रिया न वर्तते। शयन क्रिया कुत्र अस्ति? यह छात्रे वर्तते। अतः शयानम छात्रम अहम पश्यामि। अवगतवान्? किम किम अस्ति इत्यत्र असधातुना या क्रिया बोध्यते सा क्रिया छात्रनिष्ठा अस्ति। किम? शयन क्रिया विशेषणतया सानच प्रत्ययार्थ कर्तरी वर्तते। कथम अत्र प्रक्रिया कथम अस्ति एकवारम् अहं दर्शयामि। एवं एवं बोधयिष्यामि। बोधय। नियमः वर्तते। अत्र पश्यन्तु, सिंह धातु अस्ति, सिंह धातु अर्थः शयन। एतत् शयन सिंह धात्वर्थ शयन साक्षात् कुत्र विशेषणमस्ति? सानच प्रत्ययार्थ कर्तरी विशेषणमस्ति। अवगतवान्? अयं कर्ता अत्र विशेषणमस्ति, छात्रः अत्र विशेषणमस्ति। क्रमम् अवगतवान् न वा? सिंह धात्वर्थः शयनं कुत्र विशेषणमस्ति? सानच प्रत्ययार्थ कर्तरी। कर्ता कुत्र विशेषणमस्ति? छात्र इत्यत्र। छात्रः कुत्र विशेषणमस्ति? अस्ति इत्यत्र। बोधः कथं भवति? शयान शयान अभिन्न छात्र कर्तृक भवन क्रिया इति शाब्दबोधः भवति। अत्र कृदन्त स्थले किं भवति? या क्रिया वर्तते सा क्रिया कर्तरी विशेषणतया भासते। सानच प्रत्ययार्थ कर्तरी विशेषणतया सर्वदा कृदंत स्थले सर्वदा कृत प्रत्ययार्थः कर्ता विशेषणतया एव भासते। अत्र यः छात्रः वर्तते विशेषण विशिष्टः छात्रः, तस्य भवन क्रिया बोधनाय अस्ति इति विशेषणम्। शयन क्रिया विशिष्टः छात्रः अस्ति। न न न सः अर्थः न। इदानीं शयन क्रिया विशिष्टः कः अस्ति? छात्रः। छात्रः शयानः अस्ति खलु। छात्रः शयानः इति कथनेन अस्माकं आकांक्षायाः निवृत्तिः न भवति। शयानः छात्रः अस्ति, आसीत्, भविष्यति वा, यावत् पर्यन्तम् अत्र क्रियायाः प्रयोगः न क्रियते तावत् पर्यन्तम् आकांक्षायाः निवृत्तिः न भवति। केवलम् एतावदेव वदामि। शयानः छात्रः, भवताम् आकांक्षा वर्तते अस्ति, आसीत्, भविष्यति वा। यदा अस्ति इत्यस्य प्रयोगः क्रियते तदा आकांक्षा निवृत्ता। तदनन्तरं छात्रः शयानः अस्ति इत्युक्ते भविष्यति आसीत् वा इति आकांक्षा न भवति। एवं खलु। अतः कृदन्तस्थले क्रियायाः प्रयोगः किमर्थं? निराकांक्ष अर्थबोधनाय। यावत् पर्यन्तं कृदन्तस्थले
क्रियायाः प्रयोगः न क्रियते तावत् निराकांक्ष अर्थबोधः न भवति। एवं खलु पठन् छात्रः, अत्र छात्रनिष्ठा एका क्रिया पठन क्रिया अवगम्यते, किन्तु पठन छात्रः, पठन्तौ छात्रौ, पठन्तः छात्राः, एवमेव वदामि पठन्तः छात्राः, तर्हि भवतां निराकांक्ष अर्थबोधः जायते। पठन्तः छात्राः सायंकाले पठन्तः छात्राः भविष्यन्ति, भविष्यन्ति इति क्रियावाचक शब्दस्य प्रयोगः क्रियते चेत् आकांक्षायाः निवृत्तिः भवति न वा? भवति। तर्हि कृदन्तस्थले किमर्थं क्रियायाः प्रयोगः कर्तव्यः? आकांक्षा निवृत्त्यर्थम्। एवं खलु तिङन्तस्थले यदि एकस्य क्रियावाचकस्य शब्दस्य प्रयोगः कृतः तदा तु आकांक्षायाः निवृत्ति सुतरां भवति। छात्रः अस्ति, निराकांक्ष अर्थबोधः जातः न वा? नहीं समझ में आया? तर्हि अतः तत्र द्वयोः क्रियावाचक पदयोः प्रयोगः न क्रियते। अवगतवान्? इति अस्ति भवतां कृते। भवतां कृते अत्र या शयन क्रिया वर्तते, एवं खलु, तर्हि यदि प्रत्ययस्य कश्चन अर्थः वर्तते, कर्ता कर्म इत्यादि, तदा सिंह धातु उपस्थाप्या क्रिया तस्मिन् अर्थे विशेषणं भवति। यदि अत्र भाव प्रत्ययः वर्तते चेत् कृदन्तस्थले धातुना उपस्थाप्या एव क्रिया सिद्धावस्थापन्ना भवति। क्रियायाः वैविध्यं वर्तते, साध्यावस्थापन्ना क्रिया, सिद्धावस्थापन्ना क्रिया। यथा पाठः, पाठः अत्र पठ धातुः घञ् प्रत्ययः, अयं घञ् प्रत्ययः भावे इति अर्थे विहितः। तदा घञ् प्रत्ययेन सिद्धावस्थापन्नः क्रिया बोध्यते, न तु साध्यावस्थापन्नः क्रिया। सिद्धत्वं नाम किं? तर्हि क्रियान्तराकांक्षा उत्थापकतावच्छेदक रूपवत्वं, भूषणसारे एव उक्तम्। तर्हि कृदन्तस्थले क्रियान्तराया यत्र सिद्धा क्रिया बुध्यते तत्र नूनं क्रियान्तरायाः आकांक्षा भवत्येव। अतः आकांक्षा निवृत्त्यर्थं पाठः अस्ति इति प्रयोगः क्रियते। एवं लट् लका लटः स्थाने एव क्षत्रि प्रत्ययः सानच् प्रत्ययः भवति। एवं सूत्रं तु वर्तते, किन्तु अत्र शानच् प्रत्ययः सिंह धातोः सानच् प्रत्ययः लटः सत्रि सानचौ प्रथमा समानाधिकरणे इति सूत्रेण जातः। तदा रूपं किं निष्पन्नं? शयानः। एवं खलु, किन्तु भ्राता शयानः इति कथनेन निराकांक्ष अर्थबोधः न भवति खलु। अर्थबोधस्तु लोकानुसारेण भवति। सूत्रं तु केवलं प्रयोगस्य साधुत्वं विधत्ते। शयानः इति प्रयोगः साधु, तत्र प्रमाणम् अस्ति लटः सत्रि सानचौ प्रथमा समानाधिकरणे। निराकांक्ष अर्थबोधः तु लोकानुसारेण भवति। एवं खलु, यदि लोके एवमेवम् उच्यते तेषां यदि निराकांक्ष अर्थबोधः भवति तर्हि इदानीं तिप्तश्च इति सूत्रेण भवति गच्छतु इत्यादि प्रयोगानां साधुत्वं विधीयताम्। किन्तु यदि निराकांक्ष अर्थबोधः प्रयोगं विनापि भवति चेत् लोकस्य भवत्येव, सूत्रं तत्र प्रतिबन्धकं न भवति। यदि बहुधा भवन्तः वदन्ति, यदि तद्रूपं साधु वर्तते किन्तु तेषाम् अर्थबोधः न भवति, तर्हि पुनः प्रकारान्तरेण स्प्लेन कृत्वा अर्थबोधं कारयन्ति भवन्तः इति। इयं मर्यादा लोकानुसारिणी मर्यादा वर्तते। लोके यथा भवति तद्वत् भवन्तः बोधयन्ति। लोकस्य तु
भ्राता शयानः छात्रः शयानः इत्यस्मात् निराकांक्ष अर्थबोधः न भवति, तस्मात् अस्ति इति क्रियायाः प्रयोगः क्रियते। एवं खलु? अस्तु चेत् प्रार्थनया सभायाः शांति शांति। हरि ओम। हरे राम कृष्णार्पणमस्तु। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। शारदां प्रणमाम्यहम्।